ईपीजी पाठशालायां भवतां समेषां जिज्ञासूनां स्वागतं व्याहरामि। अद्य अहम् अष्टाध्याय्याः तृतीयम् अध्यायम् आश्रित्य तद्गतान् विषयान् विवेचयितुम् ईहे। यद्यपि सम्पूर्णोऽप्यम् अध्यायः धातुम् उद्दिश्य विहितानां प्रत्ययानां विद्यते। अनेके प्रत्ययाः सन्ति, किञ्च क्षेत्रमपि कृत्प्रत्ययानां, किञ्च धातुतः विधीयमानानाम् अन्येषां प्रत्ययानां विततं विद्यते। अथापि स्वल्पीयसाकालेन संक्षेपतः समेषां विषयानां संक्षेपणं कर्तुं यतिष्ये। प्रथमं सूत्रं विद्यते अत्र प्रत्ययः। वस्तुतः प्रतीयते विधीयते इति प्रत्ययः एका व्युत्पत्तिः श्रूयते, किञ्च प्रत्याययति इति प्रत्ययः इत्यपि व्युत्पत्तिः भाष्ये दृश्यते। वस्तुतः तत्तत् प्रत्ययार्थप्रत्ययायकत्वे सति मुनित्रयेण संकेतसम्बन्धेन प्रत्ययपदवत्वं यत्र वर्तते स प्रत्ययः इति निश्चीयते। केवलं प्रतीयते इति विधीयते प्रत्ययः इति स्वीक्रियेत तर्हि एको यणचि इत्यत्र यण विधीयते तस्यापि प्रत्ययत्वं स्यात्, आगमस्य आदेशस्य च प्रत्ययत्वं मा भूत् इत्येतदर्थं प्रत्ययपदम् अत्र योगरूढपदत्वेन स्वीक्रियते। इदानीम् अयं तृतीयाध्यायः, चतुर्थाध्यायः, पञ्चमाध्यायश्चेति अध्यायत्रयं प्रत्ययाध्यायत्वेन स्वीक्रियते। प्रत्ययः इत्यतः आरभ्य निष्प्रमाणिश्च इति सूत्रं यावत् केवलं पाणिनिः प्रत्ययानां विधानं करोति। अद्य तृतीयाध्यायः अस्माकं समक्षं वर्तते। अतो हेतोः आदौ भगवान् पाणिनिः प्रत्ययस्य सामान्यं स्वरं वदति, आद्युदात्तश्च। प्रत्ययः कुत्र भवतु इत्यत्रापि नियमनं करोति। प्रत्ययः प्रकृतेः अनन्तरं भवति, परश्च इति सूत्रेण तद्बोधितं भवति। परशब्दः दिग्वाची वर्तते। अतो हेतोः अन्यारादितरर्थे दिक्शब्दाञ्चूत्तरपदाजाः युक्ते इति सूत्रेण दिग्योगे पञ्चमी विधानात् अत्र प्रकृतेः परः प्रत्ययः इत्यर्थो जायते। किञ्च प्रत्ययस्य स्वरः कः इति जिज्ञासायाम् आद्युदात्तश्च इति प्रथमं सूत्रं। परन्तु प्रत्ययेष्वपि यः सुप्रत्ययः यश्च पित् प्रत्ययः अनुदात्तौ सुप्पितौ, सुप्रत्ययः पित् प्रत्ययश्च अनुदात्तः भवति इत्यपि सूत्रान्तरेण नियमनं कृतम्। एतदनन्तरं दृश्यते यत् सन् प्रत्ययस्य विधानं। वस्तुतः धातवः द्विविधाः भवन्ति, कृत्रिमाः धातवः, अकृत्रिमाश्च धातवः। ये भूवादिव धातवः इति सूत्रेण येषां धातुत्वं कृतं, ये च अकृत्रिमाः धातवः सन्ति तेभ्यः प्रत्ययविधानेन, सनादिप्रत्ययविधानेन पुनः तेषां धातुत्वं क्रियते। अतो हेतुः सनाद्यन्ताः धातवः इति सूत्रेण तेषां धातुत्वं जायते। उभयविधात् धातोः कृतादयः प्रत्ययाः स्युः इत्यदर्थं पूर्वं धातुत्वसम्पादकप्रत्ययानां सनादीनां यथा उक्तं द्वादशामी सनादयः, तर्हि सनादिप्रत्ययानां विधानं प्रागेव क्रियते। एते सर्वे स्वार्थिकाः प्रत्ययाः। सन्नन्तात् एतस्मात् धातोः पुनः ते प्रत्ययाः तिङ्च प्रत्ययाः भवन्तु एतदर्थं पूर्वं तेषाम् उपपादनं क्रियते, येन उभयविधादपि धातोः कृत्प्रत्ययाः तिङ्प्रत्ययाश्च भवेयुः। सर्वप्रथमः प्रत्ययः वर्तते गुप्तिस्किद्भ्यः सन् इति सूत्रेण विधीयमानः सन् प्रत्ययः। जुगुप्सते एवं तत् रूपं निष्पद्यते। एतदनन्तरं मान् बध् दान् शान्भ्यो दीर्घश्चाभ्यासस्य इति सूत्रेण अभ्यासदीर्घद्वारा सन् विधानेन च तत्र मीमांसते इत्यादीनि रूपाणि तत्र निष्पाद्यन्ते। पुनः इच्छार्थक सनो विधानाय एकं सूत्रं वर्तते, धातोः समानकर्तृकात् इच्छायां वा। वस्तुतः अत्र धातोः इति पञ्चम्यन्तस्य पूर्वं प्रयोगो दृश्यते। पुनः धातोरेकाचोहलादि क्रियासमविहारे यङ्
इति यङ् विधायके सूत्रेपि धातोः इति पञ्चम्यन्तस्य प्रयोगः दृश्यते। पुनः अनन्तरं प्रत्ययानां सनादीनां विधानानन्तरं धातुः इति एकं पृथक् सूत्रं वर्तते। वस्तुतः अयं सन् प्रत्ययः धातुः विहितः नास्ति, यतो हेतोः सनादीनाम् आर्धातुकत्वं नास्ति। आर्धातुकत्वाभावे एव आर्धातुकनिमित्तकं कार्यम् अत्र न भवति। अत्र पुनः धातुः कर्मणः समानकर्तृकादिच्छायां वा इच्छाकर्मीभूतः यः व्यापारः तद्वाचकात् धातोः संविधानाय एकं सूत्रम् अत्र उपादीयते। तच्च सूत्रं वर्तते धातोः कर्मणः समानकर्तृकात् इच्छायां वा। वस्तुतः अत्रैव क्रमे सुप आत्मनः क्यच् यदा आत्मनः पुत्रम् इच्छति इति पुत्रीयति, अत्र क्यच् जायते। पुनः अत्रैव क्रमे पुत्रकाम्यति इति काम्यच् प्रत्ययोपि विधीयते। पुनः अत्र उपानादाचारे इति सूत्रेण क्यचादि भवति। एवं सुप् क्यच् काम्यच् इत्यादिदयः समीपी प्रत्ययाः सन् क्यच् काम्यच् इत्यादि समीपी प्रत्ययाः। किञ्च अत्रैव पुनः नमो वरिवश्चितृङ्गः क्यच् इति क्यच् प्रत्ययः मुण्ड मिश्र इत्यादिभ्यश्च विधीयमानः प्रत्ययः णिच् प्रत्ययः। पुनः अत्रैव यङ् प्रत्ययोपि विधीयते क्रिया समभिहारे अर्थे। एका क्रिया एकश्च व्यापारः वारं वारं क्रियते, किञ्च एतदर्थे भृशार्थी भवति सा क्रिया, तदानीम् एवं भूतात् धातोः अत्र यङ् प्रत्ययः विधीयते। यथा वारं वारं पठति इति पापठ्यते, वारं वारं पचति इति पापच्यते, अत्र यङ् प्रत्ययः जायते। ङित्वात् अत्र आत्मनेपदं भवति। एवमेव पुनः सत्यापपाशरूपवीणा इत्यादि सूत्रेणापि णिच् प्रत्ययः भवति। सत्यापयति इत्यादिकं रूपं निष्पद्यते। अयमेव णिच् पुनः हेत्वर्थे भवति, हेतुमति च इति सूत्रेण। एवं यत्र प्रतीतिः जायते, यथा रामः गच्छति, गच्छन्तं रामं कश्चित् प्रेरयति, तर्हि प्रेरणार्थकः अत्र णिच् भवति हेतुमति च इति सूत्रेण। एवमेव कण्वादिभ्यः यक् इति यक् विधीयते, ऋतेरियङ् इत्यत्र इयङ् विधीयते। अन्ये च प्रत्ययाः कमेर्णिङ् इति सूत्रेण णिङ् प्रत्ययः विधीयते। अन्ये च आयादयः आर्धातुके वा इति आयादयः आर्धातुके परे विकल्पेन आयादयः भवन्ति इत्यादि बोधकानां समेषां प्रत्ययानाम् अत्र क्रमेण विधानं वर्तते। अन्ते सर्वानपि प्रत्ययान् उक्त्वा सनाद्यन्ताः धातवः इति सूत्रेण तेषां धातुत्वं क्रियते। एतत् प्रत्ययान्तानां समेषां पुनरेव धातुत्वम् एतेन जायते। एतदनन्तरं दृश्यते यत् ये च विकरणाः सन्ति, विकरणेष्वपि दृश्यते यत् केचन अन्तरङ्गाः तदपेक्षया केचन बहिरङ्गाः। यथा आर्धातुकाः सार्धातुकाः सन्ति। ये च स्य सिच् इत्यादयः आर्धातुकाः विकरणाः सन्ति, ते प्राक् अन्तरङ्गत्वात् पूर्वं विहिताः। ये च शबादयः सन्ति सार्वधातुकाः, ते अनन्तरं विहिताः। तदपेक्षया अन्तरङ्गत्वात् तेषां पूर्वं विधानं, बहिरङ्गत्वात् तेषाम् अनन्तरं विधानं। ये च विकरणाः सन्ति तेषां विधानानन्तरं पुनः हलः श्नः शानज्झौ इत्यादीनामपि अत्र अनुशासनं दृश्यते। शानचोपि अनुशासनं दृश्यते। एवमेव अत्र छान्दसम् एकं सूत्रं वर्तते, व्यत्ययो बहुलं। वस्तुतः इदं सूत्रं सर्वमपि व्यत्ययतया उपस्थापयति। यत् ये च विकरणाः प्रोक्ताः ते सर्वेपि छन्दसि बाहुल्येन विकल्पेन भवन्ति। कस्मादपि धातोः किं विधोपि विकरणो भवति, अत्र व्यत्ययः दृश्यते। न केवलम् अत्रैव अपि तु सुपि तिङि वचने पुरुषे सर्वत्रापि व्यत्ययमिच्छति सूत्रकृत् बाहुलकात्। एका कारिकापि अत्र प्रथते, तस्याः कारिकायाः इदानीं विवेचनं न क्रियते। पुनः अत्र कर्मवत् कर्मणा तुल्यक्रियः इति एकं सूत्रं वर्तते। कर्ता कर्मद्भावं प्राप्नोति, तस्य विवेचनम् इत्थं कर्तुं शक्यते। नुल्तृचौ इत्यतः आरभ्य मन्ये बहवः प्रत्ययाः सन्ति, येषां विधानं कृतं विद्यते। यथा णुल् प्रत्ययः, यथा पाचकः, हालकः, अध्यापकः, तृच् प्रत्ययः, पक्ता, अध्यापयिता, किञ्च द्रष्ट्री, द्रष्टा, हर्ता, भर्ता इत्यादीनां रूपाणां सिद्धिः तृच् प्रत्यययोगेन भवति। कर्त्री, हर्त्री, भर्त्री इत्यादीनां रूपसिद्धिः अनेन सञ्जायते। एवमेव गेहे कः, आतश्चोपसर्गे, आतोनुपसर्गे कः
इत्यादिभिः सूत्रैः कप्रत्ययस्य विधानं क्रियते। एवम् अस्माभिः दृश्यते बहवः प्रत्ययाः विहिताः सन्ति। तद्यथा ञुट् प्रत्ययः वुन् प्रत्ययः पूर्वं अस्य पादस्य समाप्तिं यावत् शुद्धेभ्यः धातुभ्यः नाम उपपदरहितेभ्यः धातुभ्यः प्रत्ययाः विहिताः। कर्मण्यन् इत्यतः आरभ्य ये प्रत्ययाः सन्ति ते उपपदयुक्तेभ्यः धातुभ्यः सोपपदधातुभ्यः अणादिप्रत्ययाः विहिताः सन्ति। यथा तत्र विधाने अस्माभिः द्रष्टुं शक्यते कर्मण्यन् इत्यनेन अन् विधीयते, आतोनुपसर्गे कः इत्यनेन कः विधीयते, पुनः अत्रैव हरते नुविद्यमने अच् इत्यनेन अच् विधीयते, पुनः चरेष्टः इति सूत्रेण ट प्रत्ययः विधीयते। एवमेव एजे खस् इत्यनेन सूत्रेण खस् प्रत्ययः विधीयते। किञ्च एतदनन्तरम् अत्रैव प्रियवशे वदः खच् इति सूत्रेण खच् विधीयते। तर्हि खित्तनव्यस्य इत्यस्य प्रवृत्तिः भवति, मोहः प्रवृत्तिर्भवति। तेन वाचं यमः किञ्च दुषत्परयोस्तापेति सूत्रेण दुषन्तपः परन्तपः प्रियं वदः वशं वदः इत्यादि रूपाणाम् अत्र सिद्धिः अस्माभिः द्रष्टुं शक्यते। एवमेव टक् प्रत्ययः विधीयते। बहूनां प्रत्ययानां विधानम् अत्र अस्माभिः द्रष्टुं शक्यते। सत्सु द्रुः युद् भिदिच्छिद् जिनीराजाम् उपसर्गेऽपि क्विप् इति सूत्रेण क्विप् प्रत्ययस्य विधानं दृश्यते। एतेन प्रत्ययेन उपनिषत् इति रूपस्य सिद्धिर्जायते। भजो न्विः यथा अंशं भजति इति अंशभाक् इति यद्रूपं सम्पद्यते तत् न्विप्रत्ययोगेन भवति। एवमेव बहूनां प्रत्ययानां विधानम् अस्माभिः अत्र द्रष्टुं शक्यते। तद्यथा सुप्यजातौ निस्ताच्छिल्ये इति अत्र निनि प्रत्ययः क्रियते। यद्यपि नन्दी ग्रही पचादिभ्यो ल्युञ्यचः इति सूत्रेणापि नन्द्यादिभ्यः ल्यु पचादिभ्यः अच् किञ्च ग्रह्यादिभ्यः निनि प्रत्ययो विधीयते, क्रमेण यथासङ्ख्यं विधीयते। परन्तु अत्र पुनः सुपि उपपदे निनेः विधानं भवति। एतच्च विधानं ताच्छिल्ये अर्थे प्रतीयमाने भवति। अतः उष्णं भोक्तुं शीलं यस्य स उष्णभोजी, शीतं भोक्तुं शीलं यस्य स शीतभोजी, अत्र शीलार्थस्य प्रतीतिः भवति इति विशेषः। एवमेव अत्रैव क्रमे आत्मानं पण्डितं मन्यतेति पण्डितं मन्यः पण्डितमानी पण्डितं मन्यः इति रूपद्वयम् अत्रैव निष्पाद्यते। अत्रैव क्विप् प्रत्ययस्यापि विधानं दृश्यते। ब्रह्म भ्रूण वृत्रेषु क्विप् एतेषु उपपदेषु धातोः क्विप् जब् भवति। तेन ब्रह्मः भ्रूणः वृत्रः इत्यादीनां रूपाणां सिद्धिर्दृश्यते। एवमेव पुनः छन्दसि विधीयमानानां प्रत्ययानां यथा छन्दसि लिटः कानज्वा यथा तेषां विधानं दृश्यते। अत्र अस्माभिः इत्थं वक्तुं शक्यते यत् एतदनन्तरं कृत् प्रत्यये इत्थं विभागः द्रष्टुं शक्यते यत् केचन प्रत्ययाः भूते इत्यधिकृत्य विहिताः, केचन प्रत्ययाः वर्तमाने इति अधिकारे विहिताः, केचन प्रत्ययाश्च भविष्यति इत्यधिकारे विहिताः। एतेन ज्ञायते यत् पाणिनिः कालानुरोधात् भूतकालिकाः प्रत्ययाः, वर्तमानकालिकाः प्रत्ययाः, भविष्यत्कालिकाश्च प्रत्ययाः इति कालानुरोधेन प्रत्ययानां विधानं कृतं, तेषाम् अनुशासनं च कृतं। सर्वप्रथम भूते इत्यधिकृत्य प्रत्ययानां विधानं दृश्यते। तत्र भूते इत्यत्र दृश्यते भूतार्थकाः केचन प्रत्ययाः अत्र सन्निविष्टाः सन्ति। तद्यथा भूताधिकारे प्रत्ययाः भवन्ति यथा कर्णेयजः। तर्हि कर्णेयजः एतेन सूत्रेण विधीयमानः यः प्रत्ययः भूते भवति। एवमेव यथा दृशे क्वणिप्, यदि पारं दृष्टवान् स पारदृष्ट्वा अत्र क्वणिप् प्रत्ययः दृश्यते। एवमेव राजनयुधिक्रियः इति सूत्रेण विधीयमानः क्वणिप् प्रत्ययः राजयुद्ध्वा किञ्च राजकृत्वा अत्र दृश्यते। एवमेव निष्ठा प्रत्ययोपि क्तक्तवतु निष्ठा इति सूत्रेण विधीयमानः क्तप् प्रत्ययः किञ्च क्तवतु प्रत्ययः सोऽपि भूतकाले भवति। अतः गतवान् गतः इति इत्यत्र विधीयमानः प्रत्ययः भूते अर्थे दृश्यते। किञ्च सुयुजोर्ङणिप् सुत्वन् यज्वन् इत्यत्र रूपं निष्पद्यते सुत्वा, तत्रापि भूतकाले प्रत्ययः दृश्यते। एवमेव छन्दसि लिट्, अयं लिट् प्रत्ययः भूतकाले भवत्येव। पुनः लिटः कानच् चक्राणः इति यद्रूपं भवति तत् छान्दसं रूपं लिटि दृश्यते, भूतकाले दृश्यते। एवमेव लङ्लकारः किञ्च अनेकेषां बहूनां लकाराणां भूतकालिकानाम् अत्र अनुशासनम् अस्माभिः दृश्यते। परोक्षे लिट् इत्यपि अत्रैव अनुशिष्टम्। एतेषां प्रत्ययानां
विधानम् अत्र अस्माभिः दृश्यते। पुनः वर्तमाने लट् इत्यतः आरभ्य वर्तमानकालिकाः प्रत्ययाः अत्र अनुशिष्टाः। तत्र प्रथमः प्रत्ययः लट् प्रत्ययः, वस्तुतः अयं लकारः, यथा गच्छति इत्यत्र यः लट् लकारः स वर्तमानकाले अर्थे विधीयते। एवमेव लटः स्थाने लटः सत्रशाणतः प्रथमासमानाधिकरणे गच्छन् पठन्, वस्तुतः गच्छन्तं बालकं पश्य इत्यत्र अप्रथमासमानाधिकरणे विधानात् अत्र गच्छन्तं बालकं पश्य इत्यत्रैव शत्रिप्रत्ययः, किञ्च यजमानं बालकं पश्य इत्यत्रैव शानच् प्रत्ययः विधीयते। प्रथमासमानाधिकरणे तस्य निषेधः वर्तते, तथापि लोके तस्य विधानं दृश्यते। संबोधनेपि किञ्च लक्षणहेतुक्रियायाः इति सूत्रेण भजन् भक्तः मुच्यते। अत्र भजन् इत्यत्र यः शत्रिप्रत्ययः स लक्षणे वर्तते, किञ्च हरिं पश्यन् मुच्यते, तत्र हेतौ शत्रिप्रत्ययः दृश्यते। एवं लक्षणबोधकोऽपि शत्रिप्रत्ययः भवति। शत्रिप्रत्ययः शानच् प्रत्ययः इति प्रत्ययद्वयं सत्संज्ञकं भवति इति तौ षत् इति सूत्रेण अत्र संज्ञासूत्रस्यापि सन्निवेशः कृतः। एवमेव अधीयन् किञ्च धारयन् इत्यत्र यः शत्रिप्रत्ययः, वस्तुतः ङित्वात् अत्र आत्मनेपदेन भाव्यम्, अथापि इङ्धार्योः शत्रकृच्छ्रिणि अकृच्छ्रिणि अर्थे शत्रिप्रत्ययः भवति। इङ् धातोः धारी धातोश्च यदि अकृच्छ्रम् इत्यर्थः यदि प्रतीयते, इत्थम् अधीयन् इत्यादि रूपाणां व्यवस्थापनम् अत्र विद्यते। आक्वैस्तच्छील तद्धर्म तत्साधुकारीषु इति एकं सूत्रं विद्यते। वस्तुतः इदं सूत्रं वस्तुतः अर्थानां व्यवस्थापकं वर्तते। इतः आरभ्य क्विप् प्रत्ययविधानात् पूर्वं यावन्तः प्रत्ययाः सन्ति ते समेऽपि प्रत्ययाः तच्छील तद्धर्म तत्साधुकारीषु अर्थेषु भवन्ति इति बोधनाय इदं सूत्रम् अर्थनिर्धारणाय उपन्यस्तम्। अत्र प्रथमः यः प्रत्ययो वर्तते स प्रत्ययः वर्तते तृन् प्रत्ययः। त्रिचोः अयं भेदः यत् रूपे भेदः नास्ति, यथा कर्ता इति कर्तृरूपं तु समानमेव, अथापि परन्तु तद् योगे विभक्तिविधानं यद् भवति तत्र वैरूप्यं दृश्यते। यथा कटस्य कर्ता यदि तत्र षष्ठी भवति चेत् तर्हि अत्र तृच् प्रत्ययः इति मन्तव्यः। कटान् कर्ता इति तत्र द्वितीया दृश्यते चेत् यतोहि षष्ठ्याः निषेधः क्रियते, न लोका वे निष्ठा खलु तृणाम् इति सूत्रेण तृन् प्रत्ययस्य तत्र उपादानं वर्तते। अतः तेन योगे षष्ठ्याः निषेधेन तत्र कर्मणि द्वितीया एव भवति। यतः कटान् कर्ता इति तत्र कटस्य कर्ता, कटान् कर्ता, कटं कर्ता इति यत् भेदः दृश्यते तेन विभक्तिभेदेनैव तत्र अस्माभिः प्रत्ययभेदः कल्पयितुं शक्यते। किञ्च चित्स्वरः नित्स्वरः इति स्वरभेदोऽपि अस्माभिः अनुमातुं शक्यते। अतः अत्रैव क्रमे अन्ये च प्रत्ययाः भवन्ति, यथा इष्णुज् प्रत्ययः, घिनुन् प्रत्ययः, वुञ् प्रत्ययः, किञ्च अन्ये शाकन् प्रत्ययः, उकै प्रत्ययः, अन्ये च इणि प्रत्ययः, आलुच् प्रत्ययः, कुरच्, घुरच्, क्वरप् इत्यादयः प्रत्ययाः तत्र विधीयन्ते। यथा इन्नचि सर्तिभ्यः क्वरप्, इत्वरः, किञ्च नश्वरः, जित्वरः इत्यादीनि रूपाणि तत्र निष्पाद्यन्ते। एवमेव जागरूकः इत्यस्य अत्र निपातनमेव मन्तव्यं। जागृधातुः अत्र उकै प्रत्ययः क्रियते, तेन जागरूकः इति पदं निष्पद्यते। इत्थम् अस्माभिः अवलोकयितुं शक्यते यत् अत्रैव क्रमे सनासंसभीक्ष ऊः इति सन्नन्तात् अयम् उप्रत्ययः भवति। जिज्ञासुः, मुमुर्षुः, किञ्च विधित्सुः इत्यादीनि रूपाणि तत्र सिद्ध्यन्ति उप्रत्यययोगेन। अत्रैव पुनः स्थैसभास्पिस्कसो वरच् इति सूत्रेण विधीयमानः वरच् प्रत्ययः भवति। येन लोकप्रसिद्धः शब्दः ईश्वरः, स्थावरः, किञ्च ईश्वरः, किञ्च भास्वरः, एवं विधानि रूपाणि अत्र निष्पाद्यन्ते। यायावरः इत्यत्र वर्च् प्रत्ययविधानाय यश्च यङः इति सूत्रं वर्तते। किञ्च अत्रैव पुनः वर्तते भ्राज भ्रास इत्यादीनि सूत्राणि। भ्राज भ्रास इत्यनेन सूत्रेण अत्र क्विप् प्रत्ययः विधीयते। क्विप् प्रत्ययं यावदेव तच्छीलादीनाम् अर्थानाम् अधिकारः वर्तते, इतः प्राक् एते प्रत्ययाः वर्तन्ते। एते सर्वेपि वर्तमानकाले अर्थे प्रत्ययाः भवन्ति। इतः परम् इति स्ट्रन् प्रत्ययः, किञ्च इत्र प्रत्ययः अपि भवति। यथा अर्ति, लुधु, सु, खणसहचर इत्रः, खणित्रं, लवित्रं, पवित्रम् इत्यादीनि रूपाणि तत्र निष्पाद्यन्ते। अत्रैव वर्तमाने अर्थे पुनः क्तप्रत्ययोऽपि विधीयते। यथा तत्र
इमिदा इति धातोः इत्वात् तत्र इङितः तः इति सूत्रेण मिन्नः इति रूपं निष्पद्यते। अत्रैव पुनः मतिबुद्धिपूजार्थेभ्यश्च इति सूत्रेण वर्तमाने अर्थे क्तप्रत्ययः विधीयते। मतं बुद्धं पूजितं राज्ञां मतः राज्ञां पूजितः यत्र षष्ठीविधानं भवति। यतोहि वर्तमाने अर्थे क्तप्रत्ययः वर्तते, तस्य वर्तमाने इति सूत्रेण अत्र षष्ठीविधानम्। एतत् सर्वं विधाय तृतीयपादे भविष्यत्कालिकाः ये प्रत्ययाः सन्ति तेषां विधानं भवति। ततः प्राक् उणादयो बहुलम् इति सूत्रेण उणादिप्रत्ययानां सङ्केतः कृतः। एते प्रत्ययाः भूते भवन्ति, परन्तु मुख्यतया भविष्यत्कालिकाः ये प्रत्ययाः सन्ति तेषां विधानाय सूत्रम् उपादीयते भविष्यति गम्यादयः। ये गम्यादयः शब्दाः सन्ति ते भविष्यत्काले भवन्ति। अतः परं केचन लकाराः अपि विहिताः भविष्यत्कालिकाः, यथा यावत्पुरा निपातयोर्लट् किञ्च एवमेव अत्र पुनः तुमुन्नुलोः विधानाय एकं सूत्रं विद्यते। तुमुन्नुलौ क्रियायां क्रियार्थायां क्रियायां द्योत्यायां धातोः तुमुन् भवति, नुल् प्रत्ययश्च भवति। यथा कृष्णं दर्शको याति, कृष्णं द्रष्टुं याति इति तस्य अभिप्रायः। एवमेव अध्येतुं विद्यापीठं गच्छति, तत्र गच्छति अध्येतुं, गमनं किमर्थम्? अध्ययनार्थं। वस्तुतः यद् गमनं वर्तते सा क्रियार्था क्रिया वर्तते। क्रियार्था क्रियायां सत्यां पुनः क्रियायां यदर्थं क्रिया क्रियते सा च क्रिया गमनक्रिया। किमर्था क्रिया? अध्येतुं गमनं क्रियते, अतः क्रियार्था क्रिया वर्तते। तस्या एवं भूतायां क्रियायाम् उपपदे सत्यां धातोः तुमुन् भवति, अतः अध्येतुं गच्छति इत्यत्र अध्येतुम् इत्यत्र अधि उपसर्गपूर्वात् इङ् धातोः अत्र तुमुन् जायते। अध्येतुं गच्छति, भोक्तुं गच्छति। गमनस्य प्रयोजनं भोजनम्, अतः भोजनं गमनं वर्तते क्रियार्था क्रिया। तस्यां क्रियायाम् उपपदभूतायां पुनः धातोः तुमुन् भवति, किञ्चित् नुल् च जायते। एवमेव अत्र बहुविधाः प्रत्ययाः विधीयन्ते। अत्र घञः महाधिकारः वर्तते। ततः पद रुज विषस्पृशो घञ् इत्यतः आरभ्य मन्ये बहूनि सूत्राणि सन्ति। यैः सूत्रैः यथा भावे घञ् भवति, पाकः यागः रागः इत्यत्र घञ् प्रत्ययः भावे दृश्यते। अकर्तरिचकारके संज्ञायाम् इति सूत्रेणापि घञ् प्रत्ययः विधीयते। सोऽपि मन्ये कर्तृभिन्ने कारके अर्थे संज्ञायां च अर्थे विधीयते। एवमेव इङश्च इति सूत्रेण घञ् प्रत्ययः विधीयते। उपेत्य अस्मात् अधीते इति उपाध्यायः एवं विधानि रूपाणि तत्र अनेन सूत्रेण निष्पाद्यन्ते। अन्तिमं सूत्रं विद्यते परौ भुवो वज्ञाने, यथा परिभवः परिभावः अनादरः परिभवः परिभावस्तिरस्क्रिया इति कोशे इदं रूपं प्रथते। एतदनन्तरम् एरच् इत्यस्य अधिकारः चलति। एः इत्यस्य इकारात् पञ्चमेकवचने रूपं भवति एः। पुनः धातोः इत्यनेन समानाधिकरण्यात् विशेषणात् तदन्तविधिना इकारान्तात् धातोः अच् भवति इत्यर्थः सम्पद्यते। रूपस्यापि ग्रहणं भवति, अतः येन विधिस्तदन्तस्य इति सूत्रयोगात् तदन्तविधिना इकारान्तात् धातोः ईरूपाच्च धातोः अच् प्रत्ययः भवति इत्यर्थः निष्पद्यते। तेन अयः चयः जयः इत्यादीनि रूपाणि अत्र निष्पादयितुं शक्यन्ते। एवमेव द्वितीयं सूत्रं भवति ऋदो रप्, ऋकारान्तात् किञ्च उकारान्ताच्च धातोः अप्रत्ययः भवति, तेन करः इति निष्पद्यते, किञ्च लवः इति रूपं निष्पद्यते। अपः अधिकारः विततः वर्तते। बहुदूरं यावत् बहुभिः सूत्रैः अप्रत्ययस्य विधानं दृश्यते। तद्यथा निघो निमित्तम् इति सूत्रं यावत् अयम् अप्रत्ययः विहितो वर्तते। पुनः अत्र प्रत्ययद्वयं महत्त्वपूर्णं वर्तते। त्रिप्रत्ययः किञ्च अत्रैव अथुच् प्रत्ययः। यत्र धातुः द्वितः डु इत्यस्य संज्ञा भवति स धातुः द्वित् भवति। इमं भूतात् धातोः त्रिप्रत्ययः भवति, तेन डुपचस्पाके इति धातोः त्रिप्रत्ययेन पक्त्रिमम् इति रूपं निष्पद्यते। एवमेव यत्र टु इत्यस्य संज्ञा भवति स धातुः ट्वित् इति उच्यते। एवं भूतात् धातोः अथुच् प्रत्ययः, तेन चुबेप्रिकम्पणे इत्यस्मात् धातोः अथुच् प्रत्यये वेपथुः इति रूपम् अथुच् प्रत्यययोगेन सम्पाद्यते। एवमेव अत्र यज याच यत् विच्छ पृच्छ रच्छो नङ् इति नङ् प्रत्ययविधायकं सूत्रं विद्यते। तेन यत्नः विष्णः
किंच प्रश्नः यज्ञः इत्यादीनि रूपाणि भवन्ति। याच्या इति तु नित्यस्त्रीलिङ्गे वर्तते, तदपि रूपं सोऽपि शब्दः अत्रैव नङ् प्रत्यययोगेन एव व्युत्पाद्यते। स्वपो नन् इति सूत्रेण नन् प्रत्यययोगात् स्वप्नः इति रूपं सिद्धं भवति। अत्रैव कि प्रत्ययविधायकं सूत्रम् उपसर्गे घोः कि इति वर्तते। उपसर्गे सोपसर्गात् घू धातोः घूसंज्ञकात् धातोः अयं कि प्रत्ययः भवति, तेन सन्धिः आधिः प्रधिः समाधिः इत्यादयः शब्दाः निष्पाद्यन्ते। वस्तुतः कि प्रत्ययान्तः शब्दः पुल्लिङ्गे प्रयुज्यते, अतः सन्धिः आधिः व्याधिः इत्येते शब्दाः पुंसि प्रयुज्यन्ते। अतः परं तिन् प्रत्ययस्य अनुशासनं दृश्यते। तद्यथा स्त्रियां तिन् रतिः मतिः गतिः इत्येते शब्दाः ये भवन्ति तिन् प्रत्ययान्ताः भवन्ति, अतः स्त्रियाम् एतेषां शब्दानां प्रयोगः दृश्यते। एतदनन्तरम् अत्रैव क्रमे अप्रत्ययात् इति सूत्रेण अप्रत्ययः विधीयते। किञ्च व्रजयजोर्भावे क्यप् इज्या व्रज्या भावार्थे एतत् क्यप् प्रत्यययोगेन सिद्धिर्भवति। अत्रैव पुनः गुरुश्चहलः इति सूत्रद्वारा अप्रत्यययोगेन अप्रत्यययोगेन ये शब्दाः निष्पाद्यन्ते, तथा प्रत्ययान्तात् अयं प्रत्ययः भवति। तथा चिकीर्षा जिहीर्षा अप्रत्ययान्ताः शब्दाः प्रायः स्त्रीलिङ्गे प्रयुज्यन्ते। यथा चिकीर्षा जिहीर्षा पुत्रम् आत्मनः इच्छति इति पुत्र काम्यति पुत्रकाम्या, अत्र अप्रत्ययः स्त्रीलिङ्गे प्रयुज्यते। अप्रत्ययान्तशब्दः स्त्रीलिङ्गे, तेन पुत्रकाम्या इति रूपं निष्पद्यते। एवमेव समीहा गुरोश्चहलः, अथ गुरुमान् धातुः वर्तते, हलन्तोऽपि धातुः वर्तते, अतः समीहा इत्यत्र अप्रत्ययः भवति, तेन टापि कृते समीहा इति रूपं निष्पाद्यते। षिद् विधादिभ्यो अङ् अङ् प्रत्ययः भवति। षित्वात् जरा भिदा छिदा इत्येते शब्दाः अङ् प्रत्यययोगेन निष्पाद्यन्ते। एवमेव अत्रैव न्याससन्धो युच् इति युच् प्रत्ययः वर्तते, तेन उपासना हारणा कारणा धारणा इत्यादीनां रूपाणां सिद्धिः युच् प्रत्यययोगेन भवति। एवमेव अत्रैव रोगाख्यायां नूल्बहुलं विपादिका इत्यादि शब्दानां निष्पत्तिर्भवति। अत्रैव पुनः अत्रैव क्रमे कृत्यल्युटो बहुलम् इत्येकं सूत्रं वर्तते। कृत्यप्रत्ययः किञ्च ल्युट् प्रत्ययः बाहुल्येन भवति। कृत्यप्रत्ययः बाहुल्येन भवति, एतेन यथा भावे किञ्च कर्मणि तु कृत्यप्रत्ययाः भवन्त्येव, ततो भिन्ने अर्थेपि यथा करणे स्नाति अनेनिति स्नानीयं चूर्णं दीयते अस्मै इति दानीयो विप्रः। इदम् उदाहरणं तु प्रथितमेव। एकम् उदाहरणं स्वीक्रियतां। कर्म प्रवचनीयाः इति अधिकारः वर्तते। कर्म क्रियां प्रोक्तवन्तः इति कर्म प्रवचनीयाः। अत्र यः अनियर् प्रत्ययः स च अनियर् प्रत्ययः भूते अर्थे किञ्च कर्तरि अर्थे भवति। वस्तुतः एतद्विधानमपि कृत्यल्युटो बहुलम् इति सूत्रसामर्थ्यादेव भवति। एवमेव अत्रैव नपुंसके भावे क्तः इति क्तप्रत्यये यथा शयितं हसितम्, अत्र शयनं हसनम् इत्येव अर्थः, अतः अत्र क्तप्रत्ययः भावे वर्तते। एवमेव ल्युट् प्रत्ययोऽपि दृश्यते। यथा व्याकरणम् इति व्युत्पाद्यते, व्याक्रियन्ते व्युत्पाद्यन्ते शब्दाः अनेन, अत्र करणार्थे ल्युट् वर्तते। एवमेव अधिकरणे अर्थेपि ल्युट् अस्माभिः द्रष्टुं शक्यते। तद् यथा राजा अस्मिन् धीयते इति राजधानी, अत्र टित्वात् नी भवति, राजधानी इति पदमपि अनेनैव योगेन सम्पाद्यते। अत्रैव पुनः खल् प्रत्ययस्य विधानं दृश्यते। अस्मिन्नेव क्रमे ईषद्दुसुसु कृच्छ्रा कृच्छ्रार्थेषु खल्, यथा ईषत्करः सुकरः दुष्करः इत्यादीनि रूपाणि खल् प्रत्ययेन भवन्ति। एवमेव अत्रैव क्रमे लकाराणां विधानाय भूयांसि सूत्राणि अत्र सन्निवेशितानि सूत्रकृता। तथा वर्तमान सांफी वर्तमानवद्वा इति अतिदेशसूत्रमेकम् उपस्थाप्य, यथा वर्तमान सामीप्ये वर्तते, वर्तमानकाले यत् वर्तमानवत् भावो भवति, कदा आगतः इदानीम् आगच्छामि, तर्हि भूतार्थेपि यत्र लट् विधानं वर्तते, भवान् तत्र कदा गमिष्यति, इदानीं गच्छामि, अत्र भविष्यत्काले लट् प्रयोगः दृश्यते। विधायकं सूत्रं भवति वर्तमान सामीप्ये वर्तमानवद्वा, वर्तमानवद् भावम् इदं सूत्रं करोति। अनेकानि सूत्राणि यत्र वर्तन्ते, तत्र सूत्रेषु हेतु हेतु मतोर् लिङ् इति सूत्रं दृश्यते। यथा कृष्णं नमेत् चेत् सुखं यायात्, सुखं भवति
फलं कृष्णनमनं कारणं किंच सुखावाप्तिश्च कार्यं फलम् अतः कृष्णं नमेत् चेत् सुखं यायात् नमेत् यायात् इत्यत्र यश्च लिङ्लकारः दृश्यते स अनेन सूत्रेण विधीयते। एवमेव विधिनिमन्त्रणामन्त्रणाधीष्णसम्प्रश्नप्रार्थनेषु लिङ् लोट् च इति इत्यादिना सूत्रेण यत्र तत्र लकाराणां विधानं दृश्यते। लकारविधानं सम्पाद्य अयं पादः समापितः। अनन्तरं चतुर्थपादः आरब्धः। चतुर्थपादे प्रथमं यत् सूत्रं विद्यते धातुसम्बन्धी प्रत्ययः। अस्मिन् सूत्रे धातुपदं धात्वर्थबोधकं किञ्च धात्वर्थसम्बन्धे ये प्रत्ययाः भवन्ति धात्वर्थसम्बन्धे सति यथाकालप्रत्ययाः सन्ति ते तु भवन्त्येव अयथाकालेपि प्रत्ययाः भवन्ति। यस्मिन् काले ते प्रत्ययाः नोक्ताः तद्भिन्नेपि काले ते प्रत्ययाः भवन्तु एतदर्थम् इदं सूत्रं वर्तते। यथा सोमयाजी अस्य पुत्रो भविता। सोमयाजी इत्यत्र यः णिनि प्रत्ययः स भूते विधीयते, भविता इत्यत्र यः प्रत्ययः स भविष्यति वर्तते। तथापि अत्र सोमयाजी अस्य पुत्रो भविता इति निष्पद्यते। वसन्तदर्श इति प्रथितम् एकम् उदाहरणं साहित्यशास्त्रे। वसन् इत्यत्र लट् प्रत्ययः क्षत्रिप्रत्ययः स च वर्तमानकालिकः, ददर्श इत्यत्र लिट् प्रत्ययः स च भूतकालिकः। उभयोः सामानाधिकरण्यम् अत्र दृश्यते इत्यतः वस्तुतः एतद् यत् निदर्शनं वर्तते तत् अस्य सूत्रस्य निदर्शनं वर्तते। अत्रैव क्रमे छान्दसलकाराणां विधानं विद्यते। तत्र लेट् लकारः लिङ्गर्थे लेट् लेट् कस्मिन् अर्थे भवति लिङ्गः अर्थे ये लकाराः भवन्ति तेषां लकाराणाम् अर्थे वस्तुतः लेट् लकारस्य विधानं वर्तते। लेट् लकारे किं वैलक्षण्यं तत्र लेटो डाटो इति विधिविशेषस्यापि अत्र स्मरणं विद्यते। अत्रैव पुनः तुमर्थे के वैदिकाः प्रत्ययाः भवन्ति एतेषां विधानाय तुमर्थे से नसे नद्धे निकद्धे इत्यादीनां प्रत्ययानां विधानं वर्तते। किञ्चित् कृत्यार्थे केचन विशिष्टाः प्रत्ययाः उक्ताः तेषामपि सङ्केतो वर्तते। कृत्यार्थे तवे केन्यत्वनः त्रमारभ्य कृत्यार्थे विधीयमानानां प्रत्ययानाम् अनुशासनं विद्यते। एवमेव एतदनन्तरं नुल् प्रत्ययस्य महान् अधिकारः वर्तते। बहुभिः सूत्रैः नुल् प्रत्ययस्य विधानं वर्तते। प्रामुख्येन दृश्यते यत् यथा इतः अपि प्राक् त्वा प्रत्ययस्य विधानं दृश्यते समानकर्तृकयोः पूर्वकाले। समानः कर्ता ययोः क्रिययोः तत्र पूर्वकालिकी या क्रिया तद्वाचकात् धातोः त्वा प्रत्ययः भवति। तथा गत्वा पठामि पठनस्य कर्ता रामः किञ्च गमनस्यापि कर्ता स एव। तर्हि उभयोः क्रिययोः कर्ता समानः। अतः पूर्वकालिकी या क्रिया तद्वाचकात् धातोः त्वा प्रत्ययः भवति। तेन गत्वा पठामि किञ्च गत्वा भगवन्तम् अर्चामि त्वा प्रत्ययान्तानि रूपाणि निष्पाद्यन्ते। अतः णुलः अकारः आरब्धः। प्रथमं सूत्रं भवति आवीक्षणे णमुल् च तथा ध्यात्वा इत्यस्य अर्थे ध्यायं स्मारं भगवतीं सीतां स्मारं ध्यायं इत्यादीनि रूपाणि अत्र अस्माभिः उन्नेतुं ज्ञातुं शक्यन्ते। णमुल् प्रत्यये एव तथा अन्यथाकारम् इत्थंकारं कथंकारम् इत्यादीनां रूपाणां सिद्धिर्भवति। अत्रैव च पुनः यथा यां कन्यां पश्यति वरयति तर्हि कन्यादर्शं वरयति इत्यादि एवं विधं रूपं। किञ्च यं ब्राह्मणं जानाति तं भोजयति ब्राह्मणवेदं भोजयति इत्येवं रूपं निष्पद्यते। किञ्च अत्रैव णमुलः प्रकरणात् अनन्तरम् अत्र पुनः त्वा णमुलौ उभयोरपि प्रत्ययोः विधानं बहुभिः सूत्रैः कृतं। पुनः कर्तरि कृत् इति सूत्रद्वारा कर्त प्रत्ययस्य अर्थनिर्धारणं कृतं। येषाम् अर्थविशेषस्य उपादानं नास्ति ते कृत् प्रत्ययाः कर्तरि भवन्ति इति सूत्रस्य सामान्यः अर्थः। अत्र अर्थनिर्धारणं वर्तते यत् इमे शब्दाः कर्तरि भवन्ति कर्तरि निपात्यन्ते भव्यः गेयः प्रवचनीयः इत्येतेषां शब्दानां कर्तरि विधानं भवति। किञ्च अत्रैव तयोरेव कृत्यक्तखलर्थाः इति सूत्रद्वारा तप्रत्ययस्य खलर्थप्रत्ययस्य कृत्यप्रत्ययस्य च कः अर्थः स्यात् भावे कर्मणि एतेषां प्रत्ययानां विधानं भवति इति निश्चीयते। अत्रैव पुनः आदिकर्मणि क्तः कर्तरि किञ्च क्तप्रत्ययस्य विधानं कुत्र भवति कस्मिन् अर्थे भवति गत्यर्थाकर्मक्ष इत्यादि सूत्रेण तेषाम् अवधारणं क्रियते। अत्रैव दाशगुघ्नौ सम्प्रदाने इति सूत्रद्वारा दाशः गोघ्नः
इत्यस्य अर्थनिर्धारणं क्रियते। सम्प्रदाने अर्थे उभयोः शब्दयोः निपातनम् अत्र क्रियते। दास्यते अस्मै इति दाशः, किञ्च गो हन्यते प्राप्यते यस्मै स गोघ्नः भवति। वस्तुतः अस्य समीचीनः अर्थः न ज्ञायते, अतः पाश्चात्यैः वैदिकेषु भारतनिवासिषु आक्षेपः क्रियते इत्ते गोहन्तारः अभूवन् इत्येवं विधः आक्षेपः तत्र तत्र दृश्यते। यदि अस्य सूत्रस्य अर्थः यदि तैः ज्ञायेत तर्हि तादृशः आक्षेपः न तेन क्रियेत। एवम् अस्माभिः बहुधा दृश्यते। एतत् सूत्रानन्तरं लस्य इत्यस्य भूयान् अधिकारः दृश्यते। तत्र लस्य इत्यधिकारे लकारः लकारस्य स्थाने ये प्रत्ययाः भवन्ति, ये लादेशाः भवन्ति, तेषां विधानं दृश्यते। लस्य इति अधिकृत्य तेषां प्रत्ययानां विधानम् अत्र कृतं। तिप्तस्य सिप्त थ विब्बस्मस्त आतां झ था सा थां ध्वम् इड्वहि महि इति सूत्रद्वारा नवानां च पृथक् पृथक् प्रत्ययानाम् आत्मने पद प्रत्ययानां परस्मै पद प्रत्ययानां च विधानम् अत्र दृश्यते। पुनः अत्र टित् आत्मनेपदानां टेरे इति सूत्रम् उच्चार्य लादेशानां पुनः स्थाने ये आदेशाः भवन्ति, लादेशादेशानां तेषामपि उल्लेखः वर्तते। तद्यथा परस्मैपदानां णलतुसुस्थलतुष्णल्वमाः इत्येवं विधानि सूत्राणि वर्तन्ते, तैः सूत्रैः लादेशादेशानामपि अत्र सङ्केतः वर्तते। अत्रैव च पुनः लेटो डाटो किञ्च लेट् लकारम् उद्दिश्य ये विशेषाः विधयः सन्ति तेषां विधिविशेषाणाम् अत्र सङ्केतः वर्तते। किञ्च अत्रैव पुनः जुष् विधायकानि सूत्राणि सङ्कीर्तितानि। पुनः अत्रैव अन्ते चतुर्थपादस्य अवसाने सार्वधातुकार्धातुकयोः विधानं कृतं। किन्नाम सार्वधातुकं किन्नाम आर्धातुकम् अस्य स्पष्टं प्रतिपादनम् अत्र विद्यते। पूर्वं तिङ्सित् सार्वधातुकं धातोः विहिताः ये प्रत्ययाः तिङ् विहिताः, किञ्च षित् प्रत्ययाः ये विहिताः सन्ति ते प्रत्ययाः सार्वधातुकसंज्ञाः भवन्ति। किञ्च एतदनन्तरम् आर्धातुकं शेषः, अन्ये च ये प्रत्ययाः सन्ति ते आर्धातुकसंज्ञकाः भवन्ति। किञ्च अत्रापि ये धातुः विहिताः लिट् प्रत्ययाः भवन्ति, लिडादेशाः भवन्ति, ते पुनः आर्धातुकसंज्ञकाः भवन्ति। किञ्च लिङ्गाशिषि किञ्च आशिषि यः लिङ् लकारः वर्तते, ये लिङ्गादेशाः भवन्ति ते पुनः आर्धातुकसंज्ञकाः भवन्ति। परन्तु छन्दसि उभयथा दृश्यते। छन्दसि ये लादेशाः भवन्ति ते आर्धातुकसंज्ञकाः अपि भवन्ति, सार्वधातुकसंज्ञकाः अपि भवन्ति। इत्येवम् अस्माभिः तृतीयाध्याये चतुर्षु पादेषु ये मुख्याः विधयः सन्ति, ये च मुख्याः प्रत्ययाः सन्ति, तेषां संक्षेपेण अत्र संकीर्तनमात्रं कृतं। परन्तु एतेषां प्रत्ययानां सम्यक् ज्ञानं गुरोः सकाशात् गुरुम् उपेत्य यथाक्रमं सूत्राणां यदि अभ्यासः क्रियते तदानीमेव सम्पादयितुं शक्यते सम्यक् ज्ञानम्। अन्यथा इदानीं तु स्थालिपुलाकन्यायेन तैः विधीयमानानां प्रत्ययानां सङ्केतः कृतः, परन्तु सम्यक् ज्ञानाय यथाक्रमं सूत्रानुरोधेन अध्ययनम् अत्र अपेक्षितं वर्तते इत्युक्त्वा अहं विरमामि।